നമസ്കാരം സ്വാൻലേക്ക് എല്ലാവർക്കും സ്വാഗതം നവദുർഗാ കവചം പ്രഥമം ശൈലപുത്രീ ബ്രഹ്മചാരിണി ബ്രഹ്മചാരി ചന്ദ്രഗണ്ഡേദീ കൂഷ്മാണ്ടേദി ചതുർദകം പഞ്ചമം സ്കന്ധമാദേദീ ഷ്ടം കാത്യനീതീ ച सप्तमं कालरात्रिदि महागौरीदि चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाप्रकीर्तिदा उक्त्यानेतानि नामानि ब्रह्मणैव महात्मना अग्नीनां दह्यमानस्तु ्रुमध्ये गधोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गदाः न देषां जायते किञ्चित् अशुभं रणसङ्कटे नापादं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मिधां नूनं तेषां हृदि प्रजायते प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रगण्डेधि कूष्माण्डेधि चतुर्दगं पञ्चमं स्कन्दमादेधि षष्ठं कात्यायनीदि च सप्तमं कालरात्रिदि महागौरीदि नवमं सिद्धिदात्री च नवदुर्गाप्रकीर्तिदा उक्त्यानेतानि नामानि महात्मना ग्नीनां दह्यमानस्तु शत्रुमध्ये गधोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गदाः न देषां जायते किञ्चित् अशुभं रणसङ्कटे नापादं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मिधा नूनं तेषां हृदि प्रजायते प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रगण्डेधि कूष्माण्डेधि चतुर्दगम् पञ्चमं स्कन्दमादे षष्ठं कात्यायनीदि च सप्तमं कालरात्रिदि महागौरीदि चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाप्रकीर्तिदा उक्त्यानेतानि नामानि ब्रह्मन्नैव महात्मना अग्नीनां दह्यमानस्तु शत्रुमध्ये गधोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गदाः नादेषां जायथे किञ्चित् अशुभं रणसङ्कटे पादं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मृतां नूनं तेषां हृदि प्रजायते प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रगण्डेधी कूष्माण्डेदी चतुर्दगं पञ्चमं स्कन्दमादे षष्ठं कात्यायनीदि च सप्तमं कालरात्रिदि महागौरीदि चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाप्रकीर्तिदा उक्त्यानेतानि नामानि ब्रह्मन्नैव महात्मना अग्नीनां दह्यमानस्तु शत्रुमध्ये गधोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गदाः न तेषां जायथे किञ्चित् शुभं रणसङ्खे नापादं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मिधा नूनं तेषां हृदि प्रजायते प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रगण्डेधि कूष्माण्डेधि चतुर्दगम् पञ्चमं स्कन्दमादेधि षष्ठं कार्त्यायनीधि च सप्तमं कालरात्रिदि महागौरीदि चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाप्रकीर्तिदा उक्त्यानेतानि नामानि ब्रह्मणैव महात्मना अग्नीनां दह्यमानस्तु शत्रुमध्ये गधोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गदाः ना यधे किञ्चित् अशुभं रणसङ्खे नापादं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मिधां नूनं तेषां हृदि प्रजायते नवदुर्गाकवचम् നിരന്തരം ജപിച്ചാൽ മന്ത്രം മതി ഭയവും ദുഃഖവും രോഗവും ശത്രുക്കളും നശിക്കാൻ എല്ലാ സുരക്ഷയും കൈവരുന്നതുമാണ് ജപഫലം ശത്രുശല്യം ഉണ്ടാകുമ്പോഴും ഭയത്താൽ തളരുമ്പോഴും ദേവിയെ ശരണം പ്രാപിച്ചാൽ ആപത്തും ശോകവും ദുഃഖവും ഭയവും അശുഭവും ഉണ്ടാക്കില്ല നവദുർഗാനാമങ്ങൾ നവരാത്രി ദിവസങ്ങളിൽ മാത്രമല്ല എല്ലാ ദിവസങ്ങളിലും ജപിക്കാവുന്നതാണ് കേൾക്കുന്നത് പോലും വളരെ പുണ്യമാണ് എല്ലാവരും കേൾക്കാൻ ശ്രമിക്കുക ദേവി എല്ലാ ഐശ്വര്യങ്ങളും നൽകുന്നതാണ്